ber da atau atau we Bangana no कार्यक्रम के शुरू में ये जो पावन नगरी है उसकी शुरुआत मैं एक ऐसे आर्टिस्ट के साथ करना चाहता हूं जो इस धरती की मिट्टी की खुशबू उनकी सांसों में है सो so, Zordar Talyong ke sath Karnat Steel come on

कदन्ताय वक्रतुण्डाय गौरीतनयाय धीमहि गजेशानाय भालचन्द्राय श्रीगणेशाय धीमहि हे कदन्ताय वक्रतुण्डाय गौरीतनयाय धीमहि गजेशानाय भालचन्द्राय श्रीगणेशाय धीमहि बादी बमने जने रे बाबा नि बबा निजा बबा निधने जाने बमी मरे मरे बमानी बरे मरे बी जाना सा का चतुराय गानप्राणाय गानान्तरात्मने गानोत्सुकाय गानमन्ताय गानोत्सुकमनसे गुरुपूजिताय गुरुदैवताय गुरुकुलस्थाय दे गुरुविक्रमाय गुहप्रवराय गुरवे गुणगुरवे गुरुदैत्यकलक्षेत्रे सर्वसराराजाय गुरुपुत्र परित्रात्रे गुरुपाकर्णकर्णकाय <Santhya> गीतसाराय गीत तत्त्वाय गीत गोत्राय धीमहि गूढकुल्पाय गन्धमन्ताय गोजय बलाय धीमयी य वक्रतुण्डाय गौरीतनयाय धीमहि गजेशानाय भालचन्द्राय श्रीगणेशाय धीमहि एकदन्ताय धीमहि एकदन्त नान्त्वगणपतिगुम् हवामहे कविम् कवीनामुपमश्रवस्तमम् ज्येष्ठराजम् ब्रह्मणाम् ब्रह्मणस्पत आनः शृण्वन्नोतिभिः सीतसादनम् आसत्येन रजस वर्तमानो निवेशयन्नमृतम् मर्त्यम् च हिरण्ययेन स वितारथे देवो याति भुवन विपश्यन् अग्निन्दोतम् वृणीमहेहोतारम् विश्ववेदसम् अस्य यज्ञस्य सुक्रतुम् येषामीशे पशुपतिः पशूनाञ्चतुष्पदमुत चद्विपदा निष्क्रियतोयञ्जियम् भागमेतुरायस्पोषायजमानस्य सन्तु ओ अधिदेवता प्रत्यधिदेवता सहिताय आदित्याय नमः ओ आप्यायस्व समेतु ते विश्वतः सोम वृष्णियम् भव अप्सु मे सोमो अब्रवेदन्तर्विश्वानि भेषजा अग्निम् च विश्वशम्भुवमापश्च विश्वभेषजीः एकपदी द्विपदि स चतुष्पदी अष्टापदी नवपदि बभूवुषी सहस्राक्षरपरमे व्योमन् ओ अधिदेवता प्रत्यधिदेवता सहिताय सोमाय नमः अग्निर्मूर्ध् दिवः ककुत्पतिः पृथिव्या अयम् अपागुम् रेतागुंसि जिन्वती स्यो ना पृथिविभवा नृक्षरनिवेशनी यच्छ नः शर्म क्षेत्रस्य पतिना वयगुम् हिते जयामसि मश्वम् पोषयित्मा स नो मृडातीदृशे ओ सहिताय अङ्गारकाय नमः ओ उद्बुद्ध्यस्वाग्ने प्रतिजागृह्येण मिष्टा पूर्ते स गुंसु च पुनः कृण्वस्त्वापितरम् युवानमन्वा तागुंसेत्वयितन्तुमेतम् इदम् विष्णुर्विचक्रमेऽत्रेधा निदधे पदम् समूढमस्य मूढमस्य सुरे विष्णो रराटमसि विष्णो ओः पृष्ठमसि विष्णोऽस्न्यत्रेस्थो विष्णो स्यूरसि विष्णो अर्ध्रुवमसि वैष्णवमसि विष्णवे त्वा ओ प्रत्यधिदेवता सहिताय बुधाय नमः ओ बृहस्पते अतियदर्यो अर्हाद्युमद्विभाति क्रतुमज्जनेषु यद्धीत यच्चपसर्त प्रजात तदस्मासु द्रविनन्द्ये चित्रम् इन्द्रमरुत्व इह पाहि अपि तव प्रणीति तव शूरशर्मन्नावि विवासन्ति कवयः सु ब्रह्मजज्ञानम् प्रथमम् पुरस्ताद्विश्रीमतः सुरुचो वेन आवह स उपमा अस्य विष्ठा सतश्च यो निमसतश्च अधिदेवता प्रत्यधिदेवता सहिताय बृहस्पतये नमः ओ प्रवः शुक्राय भरद्वं भरद्वम् हव्यम् मतिम् चाग्नगे सुपूतम् यो मानुषा जनो गुंषी अन्तर्विश्वानि विद्मना जिगाति इन्द्राणी बासुनारिषु सुपत्नीमहमश्रवम् न ह्यस्य अपरम् च न जरसामरते पतिः इन्द्रम्बो विश्वदस्परिहवामहे जने एभ्यः अस्माकमस्तु केवलः ओ अधिदेवता प्रत्यधिदेवता सहिताय शुक्राय नमः ॐ शन्नो देवीरभिष्टय आपो भवन्तु पीतये शय्योरभिस्रवन्तु नः प्रजापतेन त्वदेतान्यो विश्वजातानि परिता बभूव यत्कामास्ते जुगुमस्तन्नो अस्तु वयग्रस्यमपतयोरयीणा यमयमप्रस्तरमाहिसीदाङ्गिरोभिः पितृभिः संविधानः आत्त्वा मन्त्रा आः कविशस्तावहन्ते न राजन् हविषमादयस्व ओम् प्रत्यधिदेवता सहिताय शनैश्चराय नमः ॐ कयानश्चित्र आभुवदूति सदा वृधः mm. सखा कया, mm. कया सचिष्ठया वृता आयङ्गौः पृश्निरक्रमे दसनन्मातरम् पुनः mm. पितरम् च प्रयान्सुवः यत्ते देवे निरृतिरबन्धदामग्रीवास्वविचत्यम् इदम् ते तद्विश्याम्यायुषोणमध्यादथा जीवः पितुमद्धि प्रमुक्तः ओ अधिदेवताप्रत्यधिदेवतासहिताय नाघवे नमः केतुम् केतवे के पेशो मर्या अपेषसे समुषद्भिरजायथाः ब्रह्मा देवानाम् पदवेः कवीना मृषिर्विप्राणाम् मयिषो श्वे नो गृध्या नागस्वधितिर्वनागुम् सोमः पवित्रमत्येति रेभङ्गे स चित्रचित्रञ्चितयन् तमस्मे चित्रक्षत्रचित्रतमम् मयोधा चन्द्रम् रयिम् पूर्वीरम् बृहन्तम् चन्द्र चन्द्राभिर्गृणते यू वस्व अधिदेवता प्रत्यधिदेवता सहितेभ्यः केतुभ्यो नमः आदित्यादिनवग्रहदेवताभ्यो नमो नमः thank you